सर्वसुखकारक हनुमत्स्तोत्रम् शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलम् मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणम् सप्तवर्णमयं देवं हरिशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहं हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं
नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहं हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं
वायुपुत्रं नतोऽस्मि। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमं। तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं। सप्तवर्णमयं देवं हरिशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम्। अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं। सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं। रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमं। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं। सप्तवर्णमयं देवं हरिशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टादशाधिपं देवं हेमवर्णं महातनुं
नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं
वायुपुत्रं नतोऽस्मि। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहं हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं
नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहं हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहं हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं
वायुपुत्रं नतोऽस्मि। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमम्। तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलम् मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहं हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदां नृणां हनुमत्स्तोत्रमुत्तमम् तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्वलार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशं तं सुरार्चितं सुन्दरस्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं
नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम् हाहाकारमुखान्तनित्यदहनज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरशुं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहायक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं रघुपतिपदभक्तं किङ्कणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। इस प्रकार के वीडियो देखने के लिए चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री राम।